श्री दुर्गायै नमः। श्री दुर्गा अष्टोत्तर शतनाम स्तोत्रम्। ईश्वर उवाच। सतनाम प्रवक्ष्यामि शृणुष्व कमलानने, यस्प्रसादमात्रेण दुर्गा प्रीता भवेत् सती। ॐ सती साध्वी भवप्रीता भवानी भवमोचिनी, आर्या दुर्गा जया चाद्या त्रिनेत्रा शूलधारिणी, पिनाकधारिणी चित्रा चंद्रघंटा महातपः, मनोबुद्धि अहंकारा चित्तरूपा चिता चिति, सर्वमंत्रमयी सत्ता सत्यानंद स्वरूपिणी, अनंता भामिनी भाव्या भव्या भव्या सदा गतिः, सांभवी देवमाता च चिंतारत्नप्रिया सदा, सर्वविद्यादक्षकन्या दक्षयज्ञविनाशिनी, अपर्णा अनेकवर्णा च पाटला पाटलावती, पटंबरा पराधीना कलमंजरी रंजनी, अमेय विक्रमा क्रूरा सुंदरी सुरसुंदरी, वनदुर्गा च मातंगी मतंग मुनि पूजिता, ब्राह्मी माहेश्वरी चैन्द्री कौमारी वैष्णवी तथा, चामुंडा चैव वाराही लक्ष्मी सपुरुषाकृति, विमलोत्कर्षिणी ज्ञाना क्रिया नित्या च बुद्धिदा, बहुला बहुल प्रेमा सर्ववाहन वाहना, निशुंभ शुंभ हनिनी महिषासुरमर्दिनी, मधुकैटभहन्त्री च चण्डमुण्डविनाशिनी, सर्वासुरविनाशा च सर्वदानवघातिनी, सर्वमंत्र सर्वशास्त्रमयी सत्या सर्वास्त्रधारिणी तथा, अनेकशस्त्रहस्ता च अनेकशस्त्रधारिणी, कौमारी चैव कन्या च कैशोरी युवती यतिः, अप्रौढ़ा चैव प्रौढ़ा च वृद्धमाता बलप्रदा, महोदरी मुक्तिकेशी घोररूपा महाबला, अग्निज्वाला रौद्रमुखी कालरात्रि तपस्विनी, नारायणी भद्रकाली विष्णुमाया जलोधरी, शिवदूती कराली च अनंता परमेश्वरी, कात्यायनी च सावित्री प्रत्यक्षा ब्रह्मवादिनी, या इदं प्रपठे नित्यं दुर्गानां शताष्टकं नासाध्यं विद्यते देवी त्रिषु लोकेषु पार्वती, धनं धान्यं सुतं जायं हयं हस्तिमेव च चतुर्वर्गं तथा चान्ते लभेन मुक्तिं च शाश्वतीं, कुमारीं पूजित्वा तु ध्यात्वा देवी सुरेश्वरीं, पूजेत पराभक्त्या पठेनां शताष्टकं तस्य सिद्धिर्भवेत् देवी सर्वैः सुरेवरे अपि, राजानो दास्तां यान्ति राजश्रियं वाप्नोति, गोरोचना रक्तकुङ्कुमेन सिन्दूरकर्पूरमधुत्रयेण विलिख्यन्त्रं विधिना विधिज्ञो भवेत् सदा धार्यते पुरारिः, भौमास्या निशाग्रे चन्द्रे शतभिखां गते, विलिख्य प्रपठेत स्तोत्रं सा भवेत् सम्पदां पदम्। दुर्गा अष्टोत्तर शतनाम स्तोत्रम्। अम्बे माता की जय।